अथ त्रिचत्वारिंशः सर्गः। युध्यतां तु ततस्तेषां वानराणां महात्मनां रक्षसां सम्बभूवाथ बलरोषः सुदारुणः। तेहयैः काञ्चनापीठैर्गजैश्चाग्निशिखोपमैः रथैश्चादित्यसङ्काशैः कवचैश्च मनोरमैः निर्ययू राक्षसा वीरा नादयन्तो दिशो दश। राक्षसा भीमकर्माणो रावणस्य जयैषिणः। वानराणामपि च मूर्बृहती जयमिच्छताम् अभ्यधावत तां सेनां रक्षसां घोरकर्मणाम्। एतस्मिन्नन्तरे तेषा मन्योऽन्यमभिधावताम् रक्षसां वानराणां च द्वन्द्वयुद्धमवर्तत। अङ्गदेनेन्द्रजित्सार्धम् बालिपुत्रेण राक्षसः अयुध्यतमहातेजास्त्र्यम्बकेण यथान्धकः। प्रजङ्घेन च सम्पातिर्नित्यम् दुर्धर्षणो रणे जम्बुमालिनमारब्धो हनूमानपि वानरः। सङ्गतस्तु महाक्रोधो राक्षसो रावणानुज समरे तीक्ष्णवेगेन शत्रुघ्नेन विभीषणः। तपनेन गजः सार्धम् राक्षसेन महाबलः निकुम्भेन महातेजा नीलोऽपि समयुध्यत। वानरेन्द्रस्तु सुग्रीवः प्रघसेन सुसङ्गतः सङ्गतः समरे श्रीमान् विरूपाक्षेण लक्ष्मणः। अग्निकेतुः सुदुर्धर्षो रश्मिकेतुश्च राक्षसः सुप्तघ्नो यज्ञकोपश्च रामेण सह सङ्गताः। वज्रमुष्टिश्च मैन्देन द्युविदेनाशनिप्रभः राक्षसाभ्याम् सुघोराभ्याम् कपिमुख्यौ समागतौ। वीरः प्रतपनो घोरो राक्षसो रणदुर्धरः समरे तीक्ष्णवेगेन नलेन समयुध्यत। धर्मस्य पुत्रो बलवान् शुषेण इति विश्रुतः स विद्युन्मालिना सार्ध मयुध्यतमहाकपिः। वानराश्चापरे घोरा राक्षसैरपरैः सह द्वन्द्वम् समीयुः सहसा युध्वा च बहुभिः सह। तत्रासीत् सुमहद्युद्धम् तुमुलम् रोमहर्षणम् रक्षसाम् वानराणाम् च वीराणाम् जयमिच्छताम्। हरिराक्षसदेहेभ्यः प्रहूताः केशशाद्वलाः शरीरसङ्घाटवः प्रश्रुवुः शोणितापगाः। आजघानेन्द्रजित्क्रुद्धो वज्रेणेव शतक्रतुः अङ्गदम् गदया वीरम् शत्रुसैन्यविदारणम्। तस्य काञ्चनचित्राङ्गम् रथम् साश्वम् ससारथिम् जघानगदया श्रीमानङ्गदो वेगवान् हरिः। सम्पातिस्तु प्रजङ्घेन त्रिभिर्बाणैः समाहत निजघानाश्वकर्णेन प्रजङ्घम् रणमूर्धनि। जम्बुमालीरथस्थस्तु रथशक्त्या महाबलः बिभेदसमरे क्रुद्धो हनूमन्तम् स्तनान्तरे। तस्य तम् रथमास्थाय हनूमान्मारुतात्मज प्रममाथ तलेनाशु सह तेनैव रक्षसा।
नदन प्रपतनो घोरो नलं सोऽभ्यनुधावत नलः प्रपतनस्याशु पातयामास चक्षुषी। भिन्नगात्रः शरैस्तीक्ष्णैः क्षिप्रहस्तेन रक्षसा ग्रसन्तमिव सैन्यानि प्रघसं वानराधिपः। सुग्रीवः सप्तपर्णेन निजघानजवेन च प्रपीड्य शरवर्षेण राक्षसं भीमदर्शनम्। निजघानविरूपाक्षं शरेणैकेन लक्ष्मणः अग्निकेतुश्च दुर्धर्षो रश्मिकेतुश्च राक्षसः। सुप्तघ्नो यज्ञकोपश्च रामं निर्बिबिधुः शरैः। तेषां चतुर्णां रामस्तु शिरांसि समरे शरैः। क्रुद्धश्चतुर्भिश्चिच्छेद घोरैरग्निशिखोपमैः। वज्रमुष्टिस्तु मैन्देन मुष्टिना निहतोरणे। पपात स रथः साश्वः सुराट्ट इव भूतले। निकुम्भस्तु रणे नीलम् नीलाञ्जनचयप्रभम्। निर्बिभेदशरैस्तीक्ष्णैः करैर्मेघमिवांशुमान्। पुनः शरशतेनाथ क्षिप्रहस्तो निशाचरः बिभेदसमरे नीलम् निकुम्भः प्रजहास च। तस्यैव रथचक्रेण नीलो विष्णुरिवाहवे शिरश्चिच्छेदसमरे निकुम्भस्य च सारथेः। वज्राशनिसमस्पर्शो द्विविदोऽप्यशनिप्रभम् जघानगिरिशृङ्गेण मिषताम् सर्वरक्षसाम्। द्विविदम् वानरेन्द्रम् तु द्रुमयोधिनमाहवे शरैरशनिशङ्काशैः सौबिव्याधाशनिप्रभः। सौशरैरभिविद्धाङ्गो द्विविदः क्रोधमूर्छितः सालेन सरथम् साश्वम् निजघानाशनिप्रभम्। विद्युन्मालीरथस्थस्तु शरैः काञ्चनभूषणैः शुषेणम् ताडयामास ननाद च मुहुर्मुहुः। तम् रथस्थमथो दृष्ट्वा शुषेणो वानरोत्तमः गिरिशृङ्गेण महता रथमाशून्यपातयतु। लाघवेन तु संयुक्तो विद्युन्मालीनिशाचरः अपक्रम्य रथात्तूर्णम् गदापाणिः क्षितौ स्थितः। ततः क्रोधसमाविष्टः शुषेणो हरिपुङ्गवः शिलां सुमहतीं गृह्य निशाचरमभिद्रवत्। तमापतन्तं गदया विद्युन्मालीनिशाचरः वक्षस्याभिजगानाशु शुषेणं हरिपुङ्गवम्। गदाप्रहारं तं घोरमचिन्त्यप्लवगोत्तमः तां तूष्णीं पातयामास तस्योरसि महामृधे। शिलाप्रहाराभिहतो विद्युन्मालीनिशाचरः निष्पिष्टहृदयो भूमौ गतासुर्निपपातः। एवं तैर्वानरैः शूरैः शूरास्ते रजनीचराः द्वन्द्वे विमथितास्तत्र दैत्या इव दिवौकसैः। भल्लैश्चान्यैर्गदाभिश्च शक्तितोमरसायकैः अपबिद्धैश्चापि रथैस्तथा साङ्ग्रामिकैर्हयैः। निहतैः कुञ्जरैर्मत्तैस्तथा वानरराक्षसैः। चक्राक्षयुगदण्डैश्च
भग्नैर्धरणि संश्रितैः बभूवायोधनं घोरं गोमायुगणसेवितं कबन्धानि समुत्पेतुर्दिक्षु वानररक्षसाम् विमर्दयतुमुले तस्मिन् देवासुररणोपमे निहन्यमाना हरिपुङ्गवैस्तदा निशाचराः शोणितगन्धमूर्च्छिताः पुनः सुयुद्धं तरसा समाश्रिता दिवाकरस्यास्तमयाभिकाङ्क्षिणः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे त्रिचत्वारिंशः सर्गः।